వెల్కమ్ టు ఎన్ఎన్టీవీ తెలుగు న్యూస్. అనపర్తి మండలం అనపర్తిలో శ్రీ సరస్వతి అమ్మవారి ఆలయంలో అనపర్తి నియోజకవర్గ శాసనసభ్యులుగా నల్లమిల్లి రామకృష్ణారెడ్డి ఘన విజయం సాధించిన సందర్భంగా దుంగ ఏడుకొండలు మొక్కుకున్న 101 కొబ్బరికాయల మొక్కును చెల్లించుకున్న అనపర్తి శాసనసభ్యులు నల్లమిల్లి రామకృష్ణారెడ్డి ఈ కార్యక్రమంలో అనపర్తి నియోజకవర్గ ఎన్డీఏ నాయకులు, అనపర్తి మండల నాయకులు, అనపర్తి టౌన్ ఎన్డీఏ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. ओम नमस्ते रुद्रमन्यमावतो देशवे नमः भौभ्यां तव धन्मने मानो महंत मधुमानो अध्वकम्मानः मुक्षतं तदेतवा ओम देवस्य गृहे मनयोवस देवानां कवियः पार्थिवासः देवा इदं मे सदस्यमानो देवावसो दीर्घमायुः वगैरह हाँ ले श्री भगवता महाबलेस्या नवदराजस्या सिंहोदित विमानस्या महाजातमज्जे परिब्रह्माणानां एकादिवेक्षा विक्रमहादंगरा प्रतिव्याप्तस्तेजो व्यायावेकासाध्यं नयस्मिनवते ब्रह्माण्डखण्डयोर्मध्ये अदारशक्ते श्री वराहशक्ते कूर्मानन्दे दिग्गजो पर्वतस्याः लोकसप्तकस्य अथ वितरसूत्ररसाद्रमहातरपातरोभ्यः सप्तवादनास्योदरे पुण्यकृतान्निवासा सच्चिदपादिराजेशामनामन्दिते ऐरावते पुनरैकामनात्मद्योजना सुप्रेताख्यादिष्टदिक्कन्ते सुन्नदिन्नोत्तमिते मुख्यानां ग्रहाणाम् अस्मिन्यादिनक्षत्राणां तिथिवार नक्षत्रयो करणाने चन्द्रसरासे बलाने मुहूर्तलग्न होराब्जत्राणः नवांसाः ओम प्रकृताय नमः विकृताय नमः विच्चाय नमः सर्वभूताय नमः शुद्धाय नमः विभूते नमः सर्वभूताय नमः शुद्धाय नमः विभूते नमः परमात्मने नमः वाचे नमः सुप्रसन्नाय नमः रसादिमुखे नमः प्रभाय नमः दिज्जाय नमः देवाय नमः वसुधारण्ये नमः लोकमात्रे नमः पद्मसुंदराय नमः पद्मभुवाय नमः पद्ममुखे नमः पद्मनाभप्रियाय नमः श्री महालक्ष्मी देवताभ्यं सरस्वती देवताभ्यं नमः नानाविध परिमलपत्र पुष्पपूजां दुर्पयतु नारिकेलं वदोत्मिनः ओम माग्राव्यमे देवदर्शये दोदो दीपान् संसुद्धायुं दुर्विमे नैवेद्यं कोर्पवस्त्रावस्तावदेन्यं दुर्गोदेवतिमे एपि योजं हृदया आदो सच्चन्दवत्यं विमस्तः अमृताविदानसुत्तालुमे अस्तोरिमे वासमे परसुत्था आत्मनिं दुर्पयेतो कर्पूरनीराजनं ददातो वेदाहमेदं पुरुषं आदित्य वर्णं सुमाङ्गं लक्ष्मीकान्तस्य मुखे कलुतं नारदादिकं स्वीत्या देवस्मिन्यो राजदेवस्य नक्षत्राणि ओम राजाधिराजाय ब्रह्मसायिने नमो वयुम्भये श्रवणाय पूर्णमये ओम ददात्मा ओम दसच्युं ओम दसति तदा बाबोज्योतिरसमृतं ब्रह्मभूद्भवस्वरं ईशान्य सर्वविद्यानां मे सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्नादो श्री सरस्वती देवताभ्यं वेदोऽभ्यसमविद्या मन्त्रपुष्पं लोकयेतो प्राणास्यं बहुराजन्याः एतेन हेतेन्मे लक्ष्मीस्ते भूपतिर्यः अवदत्तस्य रोगं गृहीत्वा सर्वोदेवताः गणपति नहीं करना पर नहीं गणपति थैलैंड रो अनको కొంచెం ముందుకు సరే చూడండి సార్